जानुदग्निमुत्तरवेदीं खात्वा पुरुषमित्युपदधाति
मृत्युपदधाति पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति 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 ्युपदधाति पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति पर्णगुं रुक्मं पुरुषमित्युपदधाति पुष्करपर्णगुं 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 रुक्मं पुरुषमित्युपदधाति अभागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति अभागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति अभागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति जानुदग्निमुत्तरवेदीं खात्वा अभां पूरयति अभागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णम् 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 सत्यगुं रुक्मः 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 तपो वै पुष्करपर्णम् सत्यगुं रुक्मः तपो वै पुष्करपर्णम् सत्यगुं रुक्मः तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः
अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः अमृतं पुरुषः एतावद्वावा अस्ति तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वावा अस्ति यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति
अपमापमपः सर्वाः
आपमापमपसर्वाः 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 अस्मादस्मादितो मुतः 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 आपमापमपसर्वाः अस्मादस्मादितो मुतः आपमापमपसर्वाः अस्मादस्मादितो मुतः आपमापमपसर्वाः अस्मादस्मादितो मुतः अपामेव मेघमवरुन्धे अधो स्वर्गस्य लोकस्य समष्ट्यै आपमापमपसर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च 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 सहसञ्चस्करर्दिया इति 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 अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्दिया इति अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्दिया इति अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्दिया इति
वायवश्वारश्मिपतयः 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 लोकं प्रणत् छिद्रं प्रण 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 वायवश्वारश्मिपतयः लोकं प्रणत् छिद्रं प्रण वायवश्वारश्मिपतयः लोकं प्रणत् छिद्रं प्रण वायवश्वारश्मिपतयः लोकं प्रणत् छिद्रं प्रण अग्निर्वायुश्च सूर्यश्च सहसञ्जस्करर्दिया इति वायवश्वारश्मिपतयः लोकं प्रणत् छिद्रं प्रण यानुदग्निमुत्तरवेरीं खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्यर्थः त्युपददाति तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वावा आस्ति यावदेतत् यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अतो ओ स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्दिया इति वायवश्वारश्मिपतयः लोकं प्रणच्चित्रं प्रण जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वावा अस्ति यावदेतत् यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अधो स्वर्गस्य लोकस्य समष्टै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्जस्करर्दिया इति वायवश्वारश्मिपतयः लोकं प्रणच्छिद्रं प्रण जानुदग्निमुत्तरवेरीं खात्वा
अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णम् सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वावास्ति यावदेतत् यावदेवासि तदवरुन्धे कूर्ममुपदधाति अपामेव मेघमवरुन्धे अधो स्वर्गस्य लोकस्य समस्यै आपमापामपः सर्वा आह अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्दिया इति वायवश्वारश्मिपतयः लोकं प्रणच्छिद्रं प्रण ॐ शान्तिः शान्तिः शान्तिः।